All these are the leading ladies. Fine. Hey, sir, wait. Everyone, Jai Sai Ram, it is wonderful. I'm sitting right next to you, Shanti. Can you close the black button? Come, please let's go of Jai. Okay, please. And Durga Pranam and Durga Suktam lead. Okay, everybody goes. Sai Shanti aunty, you have my phone? Hey, Neeraj, where is Vibhuti? Saira. Saira, my kids are without. Sairam. Sairam, all please come to the front. Here, please. Come on, girls. వాళ్ళు ఇక్కడి నుంచి లీడ్ Everybody should be in the behind. We are coming along with Swami. Nobody should be in the. Oh. My. Ashramam Jeshthajam Brahmana Siddhasada Saraswati Vaje Virvajanivate Dhenama Vitrayavatu Ganeshaya Namaha Saraswatyai Namaha Shri Gurubhyo Namaha Harihi Om. Please start walking slowly. Everybody, and all of you come behind Swami, okay? Only the girls will lead, and small boys you can be in the front. Om Jata Vedase Sunavama Soma Marati Yato Nidahati Vedaha
स नः पर्षदति दुर्गानि विश्वानावेव सिन्धुन् दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गान् देवीगुं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गानि विश्वा पूश्च पृथ्वी बहुला न उर्वी भवातोकाय तनयाय संयोः विश्वानि नो दुर्गः जातवेदः सिन्धुन् ननावादुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानो स्माकं बोध्यविता तनूनां पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमात्सदस्थात् स नः पर्षदति दुर्गान् विक्ष्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषि कमीढ्यो अध्वरेषु सनाच्च होता नव्यच्च सत्सि स्वाञ्चा आग्ने तनुवं पिप्रयस्वास्मभ्यञ्च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्र विष्णु रनुसञ्चरेम नाकस्य पृष्ठमभि संवसानो वैष्णवीन् लोक इहमादयन्ताम् ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात् ॐ हंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात् ॐ साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात् ॐ साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः ॐ साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात् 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 ॐ अथ गणपति अथर्वशीर्षम्
श्री साईश्वराय नमः। हरिः ॐ। ॐ भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। ॐ लं नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं। ऋतं वच्मि सत्यं वच्मि, अवत्वं माम् अववक्तारम्, अवश्रोतारम्, अवदातारम्, अवधातारम्, अवानुजानमवशिष्यम्, अवपश्चातात्, अवपुरस्तात्, अवोत्तरातात्, अवदक्षिणातात्, अवचोद्वातात्, अवाधरातात्। सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः, त्वमानन्दमयस्त्वं ब्रह्ममयः, त्वं सच्चिदानन्दाद्वितीयोऽसि, त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते, सर्वं जगदिदं त्वत्तस्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो निलो नभः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वमवस्थात्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं शक्तित्रयात्मकः। त्वां योगिनो ध्यायन्ति नित्यं, त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरोम्। गणादीं पूर्वमुच्चार्य वर्णादीं सदनन्तरम्, अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्रम्। एतत्त्वमनुस्वरूपं गकारः पूर्वरूपम्, अकारो मध्यमरूपम्, अनुस्वारश्चान्तरूपम्, बिन्दुरुत्तररूपम्। नादः सन्धानम् सगुंहिता सन्धिः, सैषा गणेश विद्या गणकऋषिः। निश्चिद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि, तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं, रदं च वरदं हस्ते बिभ्राणं मूषकध्वजं, रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं, रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं,
भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च शुष्यादो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते अस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतत्सर्वशीर्षयोधीते स ब्रह्म भूयाय कल्पते स सर्वविघ्नेन बाध्यते स सर्वत्र सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमदीयानो दिवसकृतं पापं नाशयति प्रातरदीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो पापो पापो भवति सर्वत्रादीयानोपविघ्नो भवति धर्मार्थकाममोक्षं च विन्दति इदमथर्वशीर्षकमशिष्याय न देयम् यो यदि मोहात् दास्यति स पापीयान् भवति सहस्रावर्तनादं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वाग्मी भवति चतुर्थ्या मनस्कं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यानमभेति कदाचनेति यो दूर्वान् कुरयति स वैश्रवणोपमो भवति यो लाजेयति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यस्साज्यसमिद्भिर्यजति स सर्वं लभते स सर्वं लभते अष्टौ ब्रह्मणान् सम्यक् ग्राहयित्वा सूर्यश्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषत् ॐ शान्ति शान्ति शान्तिः अथ श्री रुद्र प्रश्न ॐ भूर्भुवः सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् श्री साईश्वराय नमः हरिः ॐ अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोर ऋषिः अनुष्टुप् छन्दः संकर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषस्येषु रुद्रो देवता नमः शिवायेति बीजम् शिवतरायेति शक्तिः महादेवायेति कीलकम् श्री सांब सदाशिव प्रसाद सिद्ध्यर्थे विश्वशान्तीश्वर प्रसाद सिद्ध्यर्थे विश्वशान्त्यर्थे जपे विनियोगः ॐ नमः शम्भवे च अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः मयो भवे च दर्शपूर्णमासात्मने तर्जनीभ्यां नमः नमः शङ्कराय च चातुर्मास्यात्मने मध्यमाभ्यां नमः मयस्कराय च निरूढपशुबन्धात्मने अनामिकाभ्यां नमः नमः शिवाय च ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः शिवतराय च सर्वतत्त्वात्मने करतलकरपृष्ठाभ्यां नमः ॐ नमः शम्भवे च अग्निहोत्रात्मने हृदयाय नमः
मयोभवे च दर्शपूर्णमसात्मने शिरसे स्वाहा नमः शंकराय च चातुर्मास्यात्मने शिखाय वशित मयस्कराय च निरूढपशुबन्धात्मने कवचाय हुम् नमः शिवाय च ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषट शिवतराय च सर्वत्वात्मने अस्त्राय फट भूर्भुवस्वरोमिति दिग्बन्धः ध्यानं शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकं शुद्धं पूर्णं चिदानन्दं सदाशिवमहं भजे आपातालहस्तनाथभुवनब्रह्माण्डमाविस्मरत् ज्योतिस्फाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवातामृतैः अस्तोकाकृतमेकमीशमनिशं रुद्रानुवाकाञ्जपन् ध्याये दीप्तिसिद्धये ध्रुवपदं विप्रोचिञ्चे शिवम् ब्रह्माण्डव्याप्तदेहाभसिमहिमरचभासमाना भुजङ्गैः कण्ठे कालाकपटा कलितशिशिलाश्चन्द्रकोदण्डहस्ताः त्रयक्षा रुद्राक्षमाला प्रगटहरा शाम्भवा मूर्तिभेदाः रुद्राशी रुद्रसूक्त प्रकटितभवन्तु सौख्यम् ॐ लं पृथ्वीत्वात्मकाय श्री सांब सदाशिवस्वामिने नमः गन्धं परिकल्पयामि ॐ हं आकाशतत्त्वात्मकाय श्री सांब सदाशिवस्वामिने नमः पुष्पं परिकल्पयामि ॐ यं वायुतत्त्वात्मकाय श्री सांब सदाशिवस्वामिने नमः धूपं परिकल्पयामि ॐ रं तेजोतत्त्वात्मकाय श्री सांब सदाशिवस्वामिने नमः दीपं परिकल्पयामि ॐ वं अमृततत्त्वात्मकाय श्री सांब सदाशिवस्वामिने नमः अमृतनैवेद्यं परिकल्पयामि ॐ सं सर्वतत्त्वात्मकाय श्री सांब सदाशिवस्वामिने नमः सर्वोपचारान् परिकल्पयामि लवङ्ग्यादि पंचोपचारान् समर्पयामि यथाशक्ति श्री रुद्रपारायणम् विश्वशान्त्यर्थे अहं करिष्ये ॐ श्री साईश्वराय नमः हरिः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः यात इषुः शिवतमा शिवं बभूवते धनुः शिवा शरव्या यातवतया नो रुद्रमृडया याते रुद्र शिवा तनूरघोरा पापकाशिनी तया नस्तनुभाषन्तमया गिरिशन्ताभिचाकशीः यामिषुं गिरिशन्तहस्ते विपर्शस्तवे शिवां गिरित्रतां कुरु माहि गुंसीः पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत् अद्य वोचदधिवक्ता प्रथमो दैव्योऽभिषत् अहीगश्च सर्वान् जन्मयन् सर्वा आश्रयातु धान्यः असो यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेमागुं रुद्रा अभितो दिक्षु श्रिता सहस्रशो वैशागुं एडयीमहे असो यो वसल्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरात्मयोज्याम् याश्च ते हस्त इषवः पराता भगवो वप अवतत्य धनुस्त्वगुं सहस्राक्षशतेषु ते निशीर्य शल्यानामुखा शिवो नः सुमना भव
विज्यन्दनुः कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतिर्मीडुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अश्वायुधाय नाथताय कृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् गृणक्तु विश्वतः अतो य इषुभिस्तवारे अस्मन्निदेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय द्विषीमते पथीनां पतये नमो नमो बब्लुषाय दिव्याधिने नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्छेदोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकादिभ्यो जिघागुंसभ्यो मुष्णतां पतये नमो नमो सिमभ्यो नक्तञ्चरभ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुरुञ्चानां पतये नमो नमः इषुमध्योदन्वादिभ्यश्च वो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयश्चभ्यो विसृजभ्यश्च वो नमो नमो स्यभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रभ्यश्च वो नमो नमः तिष्ठभ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यश्च सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमो कृत्सेभ्यो कृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च
वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृभ्यो दन्वकृभ्यश्च वो नमो नमो मृगयुभ्यश्वनेभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च सिद्धिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्टाय च नमो मीडुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृत्ताय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्म्याय चावस्वन्याय च नमः श्रोत्रस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्रोत्याय चावसान्याय च नमः वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुसेनाय चाशुरताय च नमः शूराय चापबिन्दते च नमो वर्मिणे च वरूधिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय चानन्याय च नमो कृष्णवे च प्रमुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने चेषु धीमते च नमः तीक्ष्णे शवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सहस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वच्याय च नमो वर्षाय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च ॐ हर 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 ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमो उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्त्रे जहनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः स्थित्याय च कूल्याय च नमः भार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च दात्याय च नमः षष्ट्याय च प्रेम्याय च नमः श्रीकत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च ग्रह्याय च नमः तल्प्याय च गेह्याय च नमः
कात्याय च गौहरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्याय च नमः पन्याय च पर्णसज्जाय च नमो पगुरमाणाय चाभिघ्नते च नमः आखिरते च प्रखिरते च नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवकेभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां रोमो येषां किञ्चनाममत या ते रुद्रशिवा तनु शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागं रुद्राय तपसे कपर्दिने शयद्वीराय प्रबलामहे मतिम् यथा न शमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रो तनो मयस्कृति शयद्वीराय नमसा विधेमते यच्छञ्चयोश्च मनुराय जे पिता तदश्चामतव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मान उक्षं तमुतमान उक्षितम् मानो वदीः पितरं मोदमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषिमानो गोषुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधीर विश्वन्तो नमसा विधेमते आराते खोग्न उत पूरुषग्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधि च देव भ्रूयता च नः शर्म यच्छद्विबर्हाः स्तुहि सुतं गतसदं युवानं मृगन्न भीममुपहत्नुमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतिर्वक्तु परिद्वेषस्य दुर्मतिरगायोः अवस्थिरामगवद्भ्यस्त्वनुष्वमीढस्तोकाय तनयाय मृळया मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधं निदाय कृत्यन्वसान आचर पिनाकं विप्रदागहि विलोहित नमस्ते अस्तु भगवः यासे सहस्रगुं हेतयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रता बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याः तेषागं सहस्रयोजने वदन्वानितमसि अस्मिन्महत्यर्णवे अन्तरिक्षे भवा अधि नीलग्रीवासितिकन्ताः शर्वा अधः क्षमाचराः नीलग्रीवासितिकन्तारिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानाम् अधिपतयो ऋषिकासक्कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पदां पतिरक्षय ऐलभृताय व्युदः ये तीर्थानि प्रचरन्ति सृगावन्तो निषङ्गिणः एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्तिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि
नमो रुद्रेभ्यो ये पृथिव्यां ये एतरिक्षे ये दिव्येषामन्नं वातो वर्षमिषवस्तेभ्यो दश प्राची दश दक्षिणा दश प्रतीची दशोदीचिर्दशोद्वास्तेभ्यो नमस्ते नो मृणयन्तु ते यं विष्णो यश्च नो द्वेष्टितं भोजं ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु ये ते सहस्रमयुतं पाशा मृत्योर्मध्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो मा विशान्तकः तेनान्येन आप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि तमुष्टिः यस्य सुदन्वायो विश्वस्य चेति भेषजस्य यक्ष्मामहेश्वौ मनसाय रुद्रं नमो देवसुरन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो यगुं शिवाभिवर्षणः सदा शिवो अग्ना विष्णु सजोषसेमा वर्धन्तु वां गिरः द्युम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे प्राणश्च मे ज्ञानश्च मे सुश्च मे चित्तं च म आधीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोतं च मे दक्षश्च मे बलं च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे गानि च मे स्थानि च मे परोगुंषि च मे शरीराणि च मे ज्येष्ठं च म आधिपत्यं च मे मन्यश्च मे भामश्च मे मश्च मे भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वश्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगश्च मे धरं च मे वसश्च मे त्वशिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यत् च मे सुगं च मे सुपदं च मरुत्तं च मरुत्तिश्च मे क्लृप्तं च मे क्लृप्तिश्च मे मदिश्च मे सुमतिश्च मे क्षरञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे शीलञ्च मे लयश्च मरुतं च मे अमृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे अभयं च मे सुखं च मे शयनं च मे शूषा च मे सुदिनं च मे ऊर्च मे सूनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सद्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च म औद्भिद्यं च मे रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयवाश्च मे नं च
मे शुश्च मे व्रीहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्माच मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे सीसं च मे त्रपुश्च मे श्यामं च मे लोहं च मे अग्निश्च आपश्च मे वीरुदश्च औषधयश्च मे कृष्णपच्यं च मे कृष्णपच्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ताम् वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे हेमश्च मे तिश्च मे गतिश्च मे अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे दाता च मे इन्द्रश्च मे विष्णुश्च मे इन्द्रश्च मे श्विनौ च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मे इन्द्रश्च मे अंतरिक्षं च मे इन्द्रश्च मे द्यौश्च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे मूर्ता च मे इन्द्रश्च मे प्रजापतिश्च मे इन्द्रश्च मे अगुंसश्च मे रश्मिश्च मे दाभ्यश्च मे तपतिश्च मे उपागंसश्च मे अन्तर्यामश्च मे ऐन्द्रवायवश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिपस्तानश्च मे शुक्रश्च मे मन्दी च मे आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऋतुग्रहाश्च मे तिग्राह्याश्च मे ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे आर्योजनश्च मे इद्मश्च मे बर्हिश्च मे वेदिश्च मे दृश्याश्च मे सुजश्च मे चमसाश्च मे रावाणश्च मे स्वरवश्च मे उपरवाश्च मे दिशवने च मे द्रोणकलशश्च मे वायव्यानि च मे पूतभृच्च मे आधवनीयश्च मे आग्नेयीन्द्रं च मे अविद्राणं च मे ग्रहाश्च मे सदश्च मे पुरोडाशाश्च मे पशताश्च मे स्मृतश्च मे स्वदाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे शक्वरी अङ्गुलयोदिशश्च मे यज्ञेन कल्पन्ताम् ऋक् च मे साम च मे सोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मे ऋतुश्च मे व्रतं च मे अहोरात्रयोर्वृष्ट्या बृहत्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रयविश्च मे त्रयवी च मे तित्यवाच मे तित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच मे तुर्यौही च मे पष्टवा च मे पष्टौही च मे उक्षा च मे वसा च मे शवश्च मे नेतच्च मे नद्वाञ्च मे धेनुश्च मे आयुर् यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् पानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रं यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे तिष्ठश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश
च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुष्षष्च मे षोडश मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे षड्विंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे षट्चत्वारिंशच्च मे वाजश्च प्रसवश्च बीजश्च कृतश्च सुवश्च मूर्धा च यश्वियश्चाञ्जायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च बृहस्पतिरुक्तामदानि विश्वे देवासु उक्तवाच पृथिवीमातर्माहिगुंसे मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासगुं शुश्रूषेण्यां मनुष्येभ्यस्तम्मा देवा अवन्तु शोभाये पितरोऽनुमदन्तु शान्ति शान्ति शान्तिः। ओम नमः शंभवे च अग्निहोत्रात्मने हृदयाय नमः मयोभवे च दशपूर्णमासात्मे शिरसे स्वाहा नमः शंकराय चातुर्मास्यात्मे शिखाय वषट् मयस्कराय पशुबन्धात्मने कवचाय हुं नमः शिवाय च ज्योतिष्ठोमात्मने नेत्रत्रयाय वषट् शिवतराय च सर्वकृत्वाग्ने अस्त्राय फट् भूर्भुवस्रोमिति द्विग्विमोकः ध्यानं शुद्धस्फटिकसङ्काशं शुद्धविद्याप्रदायकं शुद्धं पूर्णं चिदानन्दं सदाशिवं भजे। ॐ शान्ति शान्ति शान्तिः। ॐ यदक्षरपदभ्रष्टं मात्राहीनं यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तुते। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व साईश्वर। अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मामत्वा क्षमस्व साईश्वर। अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष साईश्वर। हरिः ओम तत्सत् श्री साईश्वरार्पणमस्तु। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यम्। समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु समस्तलोकाः सुखिनो भवन्तु। ॐ शान्ति शान्ति शान्तिः। ॐ साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात्। all of us please. Om साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात्। ॐ साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः।
Om Shri Sai Ram. My humble pranams at the lotus feet of our beloved Bhagavan Shri Satya Sai Baba. Sai Ram, everyone. Sai Ram. A warm welcome to each and every one of you gathered here for this most sacred and joyous centenary celebration of our beloved Bhagavan Shri Satya Sai Baba. We begun our program by offering the Purna Kumbham, Vedam, and Rudram chanting. These chants purify the space, sanctify the atmosphere, and lovingly invite Swami to preside over today's celebrations. As these sacred sounds rise, let us gently close our eyes just for a moment and feel Swami's presence filling this hall with peace, love, and divine protection. Before this, as Swami was reverently brought to the altar, we had a Vedam chanting that was offered at Swami's lotus feet. During this time, we heard the Ganapati Atirvashishyam, followed by the Shri Rudram, Prashna, to invoke auspiciousness and divine grace. Before we proceed to the other devotional activities, we have a special announcement. A basket has been placed near Swami's chair. Those who have completed their 100-day sadhanas may place their sheets there. This 100-day sadhana involved working on the Arshad Vargas, which are the 6 inner negative tendencies, chanting Sri Rudram daily, and offering the transformation at the lotus feet of our dear Lord. What a beautiful way to celebrate his centenary, through inner purification. Our next collective offering is a profound one. We will chant Om Shri Sai Ram 648 times. Not 648, 648, that's it. Just 648. We invite every devotee, children, youth, adults, and our Seva teams, if you guys can hear us outside. But before we begin, let's take a moment to understand the meaning. Om is the primal vibration, the sound from which creation itself emerged, the Shabda Brahma. Shri is Lakshmi, the giver of auspiciousness, purpose, and resources. Sai, the Divine Mother, invoked as Durga Devi, our protector and source of strength. Ram, Ra, stands for Narayana himself, and Ma is the core of the Panchakshari mantra, Namah Shivaya. So you might ask, what about Saraswati Devi? Is she not also a part of this holy trinity? Where is Saraswati Devi? Pop quiz. Where do you guys think Saraswati Devi is? Out of what? Out of earth? No, not exactly. Yes? In the instruments? Yes, in a way, yes. That's the answer. Is it what? No, not exactly. Anyone else? Anyone else think they know where Saraswati Devi is? Correct. She is the mother of speech, is she not? Without her, none of these syllables could even be uttered. In this one mantra, we invoke every divine power, or more truly, the one who stands behind them all, who is our Swami, our Sarva Devata Atita Swarupa. We chant this today for world peace, for inner transformation, and as our heartfelt birthday gift to our dear Bhagavan. As I've said previously, we will be chanting this 648 times. So everyone, raise your hand if you're going to participate. Everyone's going to participate, right? Everyone can say Om Shri Sai Ram, yeah? Very good. Okay. Om Namo Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri. So we will be chanting Om Shri Sai Ram. Okay. With deep devotion and a united heart, let us now begin chanting Om Shri Sai Ram. May these sacred vibrations spread peace within us, among us, and across the entire world. Jai Sai Ram. Sai Ram. So you have to announce now. You want me to say it?
Sairam, for some people sitting on, there is a rice packet in front of you. While you are chanting Om Sri Sairam, take one grain and put it in the bowl from the. So all this, we collect this and we'll make prasadam or donate to the shelters later. But right now, every grain we are chanting Om Sri Sairam and empowering that grain and offering to Swami. Let's start. So the kids also will get the rice. You can also do the, so basically you take one grain for every Om Sri Sairam, you offer one grain into the bowl like this. Yeah, you can share with each other. Om Sai Ishwaraya Vidmahe Satyadevaya Dhimahi Tanna Sarvah Prachodayat. Om Sai Ishwaraya Vidmahe Satyadevaya Dhimahi Tanna Sarvah Prachodayat. Om Sai Ishwaraya Vidmahe Satyadevaya Dhimahi Tanna Sarvah Prachodayat. Om Sai Ishwaraya Vidmahe Satyadevaya Dhimahi Tanna Sarvah Prachodayat. Om Sai Ishwaraya Vidmahe Satyadevaya Dhimahi Tanna Sarvah Prachodayat. Om Sai Ishwaraya Vidmahe Satyadevaya Dhimahi Tanna Sarvah Prachodayat. Om Sai Ishwaraya Vidmahe Satyadevaya Dhimahi Tanna Sarvah Prachodayat. Om Sai Ishwaraya Vidmahe Satyadevaya Dhimahi Tanna Sarvah Prachodayat. Om Sai Ishwaraya Vidmahe Satyadevaya Dhimahi Tanna Sarvah Prachodayat. Om Sai Ishwaraya Vidmahe Satyadevaya Dhimahi Tanna Sarvah Prachodayat. Om Sai Ishwaraya Vidmahe Satyadevaya Dhimahi Tanna Sarvah Prachodayat. Om Sai Ishwaraya Vidmahe Satyadevaya Dhimahi Tanna Sarvah Prachodayat. Om Sai Ishwaraya Vidmahe Satyadevaya Dhimahi Tanna Sarvah Prachodayat. Om Sai Ishwaraya Vidmahe Satyadevaya Dhimahi Tanna Sarvah Prachodayat. Om Sai Ishwaraya Vidmahe Satyadevaya Dhimahi Tanna Sarvah Prachodayat.
All of you ready? It's a 648. Please, everybody should participate. This is 100,000 times we are offering it, Swami. So this is the best way we all can. You need to do no talking, please. Sairam, all the kids, boys. Sairam boys. We all need to offer Sairam. Everybody should say Om Sri Sairam, right? We are going to chant 648. Let's see who is the. If you're all collectively can do it. Please, boys. Can you all hear me? Boys, Sairam. Okay. Ready. Om Sri Sai Ram, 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 Om Sri Sai Ram,
Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram, Om Sri Sai Ram,
Om Shri Sai Ram. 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 Om Shri Sai Ram.
Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram.
Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Sai Ram. Om Shri Om Shri Sai Ram. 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 Om Shanti Shanti Shanti. Sai Ram, please offer there's a tray coming to you. Pour the rice into the tray. Please offer all the rice, both in the plastic and into the tray, please. Both the one you. Sai Ram, no talking. Swami is here. Humble request, please no talking. All the kids.
शतवर्ष जन्मोत्सव साई शतवर्ष जन्मोत्सव Okay, sure. We're running. That's why we are playing some. Om Shri Sai Ram. Did you add those two ones I sent or no? Can we have everybody settle down, please? We have the SSSE program coming up. So until we set everything up, please maintain silence. Swami is here, please. Thank you. Sai Ram. Sairam. Om Shri Sairam, everyone. SSE kids, crisscross applesauce. Raise your hand if you're ready. Please put your hands in your lap and sit quietly. We're about to start. All the mics have to be on there first. All the mics, because I don't see anything mics there. Okay. Ranjish. So they will stand right here. Yeah, they need some space. Yeah, when the dance, we will probably move it. I just want to ask one more. Yeah, you can arrange.
share between these two. Graduates. Sairam. Sairam, can the graduates please take their places? Graduates, please take your places. Sairam, Sairam. Someone has to help them to adjust. Ready? Ready? Sairam, if you were a cutie little kid named, found you, Devansh and Saiviraj. Sairatnam, sorry. Okay, cutie kids are found. All the other kids that are not as cutie as these two, please be silent. Om Shri Sai Ram. Our next offering is something truly beautiful. The SSSE children have prepared a heartfelt musical presentation titled 100 Years in the Light of His Love. This is a centennial tribute created through weeks of practice, love, and joy. The children will narrate Swami's divine story, his birth, his early miracles, his mission, and how they will carry his message forward with the purity only children can offer. Please, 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 dear Sai family, the children humbly request that you join them in singing the chorus and joyfully clapping along. Let's fill this hall with the divine bliss Swami loves. After all, we know the SSSE wing is very close to Swami's heart.